न शास्ता न शास्त्रम न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम्। संसरणशीले एतस्मिन् संसारे स्वकं दायित्वं यथाशक्ति निभालयन्तः संस्कृतकार्यक्रमेषु रुचिमन्तः प्रियाः वार्तावलीदर्शकाः, अभिवादनपूर्वकं स्वागतं करोमि अत्र भवतां समेषामपि। वार्तावल्याः एतस्मिन् अङ्के अहमस्मि गवीश द्विवेदी। अहं च लता वशिष्ठः अपि अभिवादये वार्तावलीयं दर्शकवृन्दम्। दर्शकाः जानन्ति एव भवन्तः वार्तावल्याः प्रस्तुतिक्रमं, यत्र केन्द्रज त्रिज्यादि प्रभागेषु वयं विविधविषयान् प्रस्तुमः। विषयान्विते एतस्मिन् संसारे जीवब्रह्मणोः भवति ऐक्यं, तदेव अद्वैततत्त्वं कथ्यते भारतीय परम्परायाम्। अद्वैत सिद्धान्त प्रबोधकानि च सन्ति अनेकानि उद्धरणानि अपि। तेषु एव उद्धरणम् एकं सुभाषितरूपेण अत्र प्रस्तूयते। यथा काष्ठं च काष्ठं च समेयतां महोदधौ समेत्य च व्यपेयातां तद्वद्भूत समागमः। जिस प्रकार समुद्र में बहती हुई दो लकड़ियां कभी कभी एक दूसरे से मिल जाती हैं, पुनः अलग हो जाती हैं, उसी प्रकार इस संसार में भी प्राणियों का समागम और वियोग होता रहता है। Just like two pieces of wood floating in the sea that meet and separate, living beings in this world also come together and separate. तत्वज्ञान प्रबोधक सुभाषितात् परम् अधुना वार्तावल्याः प्रस्तुतिक्रमे प्रस्तूयन्ते सप्ताहावधौ घटिताः देशविदेशगतवार्ताः प्रवाहमयस्वरेण अवलोकयन्तु तावत्। भारतस्य भूतपूर्व प्रधानमन्त्रिणः 92-वर्षदेशीयस्य डॉक्टर मनमोहन सिंहस्य निधनमालक्ष्य देशे 7-दिनात्मकः राजकीयशोकः घोषितं गतः। तावत् राष्ट्रपतिम्, उपराष्ट्रपतिं, प्रधानमन्त्रिणं, केन्द्रीयगृहमन्त्रिणं च समेत्य अन्यैरपि नेतृभिः शोकः प्रकटितः, श्रद्धासुमनांसि चार्पितानि। तदीयः अन्तिमसंस्कारः राजकीयसम्मानेन देहलीस्थिते निगमबोधघट्टे सञ्जातः। राष्ट्रपति पदासीना द्रौपदी मुर्मु राष्ट्रपति भवने कला संस्कृति पराक्रम नवाचार विज्ञान प्रौद्योगिकी सामाजिक सेवा खेल पर्यावरणेषु उल्लेखनीय योगदानाय 17 बालेभ्यः प्रधानमन्त्री राष्ट्रिय बाल पुरस्कारं प्रदत्तवती। तत्र एतत् पुरस्कारं प्रापकेषु 14 राज्यानां केन्द्रशासित प्रदेशानां च 7 बालकाः 10 बालिकाः आसन्। अत्रान्तरे राष्ट्रपतिना बालानाम् उपलब्धयः प्रशंसिताः। प्रधानमन्त्री नरेन्द्र मोदी कुवैत देशस्य यात्राक्रमे स्वसमकक्षीयेण शेख अहमद अब्दुल्लाह अल अहमद अल सबाह इत्येतेन समं सम्मिल्य द्विपक्षीय सहयोग सम्बद्ध प्रकरणेषु विमर्शं कृतवान्। तत्र प्रधानमन्त्री मोदी तत्रत्य सर्वोच्च सम्मानेन गार्ड ऑफ ऑनर इत्येतेन सम्मानितः। प्रधानमन्त्री नरेन्द्र मोदी देशस्य विभिन्नेषु 45 स्थानेषु युगपत् आयोज्यमानेषु कार्यक्रमेषु दृश्यश्रव्य परान्तर्जालमाध्यमेन प्रधानमन्त्रिवृत्तिमेलके 170,000 युवभ्यः नियुक्तिपत्राणि प्रदत्तवान्। एताः नियुक्तयः गृहमन्त्रालये, प्रेषविभागे, उच्चशिक्षा विभागे, स्वास्थ्य परिवार कल्याण मन्त्रालये, वित्तीय सेवा विभागे, अन्येषु च विभिन्नभागेषु सन्ति। बिहार, केरल, मणिपुर, मिजोरम, ओडिशा इत्येतेषु 5 राज्येषु नूतनानां राज्यपालानां नियुक्तेः उद्घोषणा अभवत्। तत्र आरिफ मोहम्मद खान वर्यः बिहार राज्यस्य, डॉक्टर राजेन्द्र विश्वनाथ हार्लेकर वर्यः केरल राज्यस्य, अजय कुमार भल्लाः मणिपुर राज्यस्य, जनरल वीके सिंहः मिजोरम राज्यस्य, डॉक्टर हरिबाबू कंभम पतिः च ओडिशा राज्यस्य राज्यपालपदे नियुक्ताः। केन्द्रीय सहकारिता मंत्री अमित शाह त्रिपुरा राज्यस्य राजधान्याम् अगरतला इत्यत्र सहकारी क्षेत्रस्य सुदृढीकरणार्थं नैकासां परियोजनानां शुभारम्भं कृतवान्। तत्र अमित शाह राज्यस्य पूर्ववर्तिनि वामपन्थ प्रशासने वाक्प्रहारं कृतवान्। अमित शाहेन उक्तं यत् विगतेषु 35 वर्षेषु वामपन्थी प्रशासनं त्रिपुरा राज्ये केवलं स्वसंवर्गीयेभ्यः कार्यम् अकरोत्।
जम्मू कश्मीर हिमाचल प्रदेश उत्तराखण्ड राज्येषु प्रचण्ड हिमपातेन अथ दिल्ल्यां विभिन्न राज्येषु जायमानेन वृष्टिकारणेन सम्पूर्णे अपि उत्तरभारते पर्वतेभ्यः आक्षेत्राणि शीतप्रकोपः वर्धितः, जनजीवनं च दुष्प्रभावितम्। भारते प्रति 12 वर्षम् एकवारं विश्वस्य बृहत्तमस्य आध्यात्मिक धार्मिक मेलकस्य महाकुम्भस्य आयोजनं भवति। महाकुम्भेऽत्र जगतः कोटिशः श्रद्धालवः पुण्यावगाहनाय प्रयागराजस्थलं समायान्ति। तावदैषमः महाकुम्भायोजनाय उत्तरप्रदेश प्रशासनेन सजवं सर्वविधाः सज्जताः विधीयमानाः सन्ति। प्रतिभावान् प्रसन्नवदनः व्यवहारकुशलः नीतीश भारद्वाजः तदीयम् अकस्मात् गमनं हि चित्तं विदारयति। वीक्षकाः, शास्त्राणाम् अनुसारं जीवानां गमनागमनं तु दैवाधीनं। दैवायत्तमिदं सर्वे सुखदुःखे भवाभवौ। कीर्तिः यस्य स जीवति इत्यपि निदर्शयन्ति शास्त्राणि। अतः वार्तावली माध्यमेन नीतीश कीर्तिं संस्मरन्तः वयं साम्प्रतं तेनैव साधितान् साक्षात्कारांशान् अवलोकयामः। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। इत्येतादृशान् विषयान् जानन्तः अनुभवन्तः च लोकाः भावातिरेके दुःखिताः भवन्त्येव यदा कश्चन परिचितः अकस्मात् इह लोकं परित्यजति। दूरदर्शन समाचारस्य संस्कृतवार्ता सम्पादकस्य तत्प्रवाचकस्य नीतीश भारद्वाजस्य जीवनविधानमपि इत्थमेव आसीत्। ज्ञानेन्द्रियाणां संयमं समाश्रित्य स्वीय कार्येषु संलग्नेभ्यः दर्शकगणेभ्यः स्वकं प्रणतिपरं नमः प्रस्तौमि अत्र उपस्थितः अहं नीतीश भारद्वाजः। तदीयः एषः ध्वनिः अधुना संस्कृतजगतः सर्वथा विलुप्ततां गतः। आत्मविश्वासयुतः एषः युवा संस्कृतवार्ताप्रवाचकः पुनः कदापि सजीवप्रसारणे न दृष्टिगोचरः भवेत्। एषः हि नीतीशप्रवाचितायाः वार्तावल्याः प्रसारणस्य अन्तिमः प्रवाचनांशः आसीत्। दूरदर्शनसमाचारे असौ वार्ताः, वार्तावली अथ सुप्रभातम् इत्येतेभ्यः कार्यक्रमेभ्यः लोके ख्यातिं प्राप्नुवन् आसीत्। नीतीश भारद्वाजः उत्तरप्रदेशस्य बागपतजनपदस्य खेकडानगरस्य निवासी आसीत्। विप्रकुले लब्धजन्मा असौ बाल्यकालतः एव संस्कृताय रुचिमान् आसीत्। अतः प्राथमिकशिक्षायाः अनन्तरं दिल्लीस्थिते गुरुकुले श्री विश्वनाथ संस्कृतमहाविद्यालये पूर्वमध्यमादिपाठ्यक्रमार्थम् असौ प्रवेशं स्वीकृतवान्। ततः च उच्चशिक्षायै दिल्लीविश्वविद्यालयस्य हंसराजमहाविद्यालये संस्कृतप्रतिष्ठापाठ्यक्रमं प्रविष्टवान् आसीत्। महाविद्यालयीये अध्ययनक्रमे विविधासु अन्तर्महाविद्यालयीयासु प्रतियोगितासु एषः सहभागं कृत्वा पुरस्कारान् प्राप्नोति स्म। एनसीसी इत्यस्य कैडेट् अपि असौ आसीत्। सङ्गीतशास्त्रे अपि विविधपाठ्यक्रमान् उत्तीर्य सङ्गीतप्रभाकरोपाधिम् असौ प्रयाग सङ्गीतसमित्या अर्जितवान् आसीत्। अध्ययनक्रमे शिक्षाशास्त्रिकक्षीयम् अध्ययनं नीतीशभारद्वाजेन दिल्लीस्थितात् श्रीलालबहादुरशास्त्री राष्ट्रियसंस्कृतविश्वविद्यालयात् कृतमासीत्। संस्कृतविषये परास्नातकोपाधिं च असौ दिल्लीविश्वविद्यालयात् उत्तीर्णवान् आसीत्। कार्यकुशलः नीतीशः विविधाभिः संस्थाभिः सह युक्तः सन् संस्कृतप्रचारार्थं कार्यं करोति स्म। असौ सम्भाषणशिबिरमाध्यमेन सामान्यान् जनान् संस्कृतं पाठयति स्म। दिल्लीस्थितेषु विद्यालयेषु अथ संस्थासु असौ शिक्षकत्वेन विषयविशेषज्ञत्वेन च कार्यं कृतवान्। 5 वर्षेभ्यः असौ संस्कृतवार्ताप्रवाचकत्वेन आकाशवाण्या दूरदर्शनसमाचारवाहिन्या च
अतिथिकार्मिकरूपेण सम्पृक्तः आसीत्। विगतवर्षारभ्य एव दूरदर्शनसमाचारवाहिन्याम् असौ सम्पादकत्वेन नियुक्तः आसीत्। कार्यालयीयेषु कार्यक्रमेषु अपि नीतीशभारद्वाजः सोत्साहं भागं वहति स्म। स्वीयया प्रतिभया अल्पीयसि एव वयसि असौ युवविद्वान् संस्कृतक्षेत्रे प्रतिष्ठां प्राप्नोत्। अनतिचिरमेव असौ अखिलभारतीयप्राच्यविद्यासम्मेलनस्य दृश्याङ्कनादिकं कर्तुम् उडुपीं गतवान् आसीत्। गुरुकुलप्रणाल्या शिक्षितः नीतीशभारद्वाजः शैक्षिकक्षेत्रेण सह पत्रकारिताक्षेत्रे अपि स्वीयं कीर्तिमानं स्थापितवान्। परं हा दैव, उज्जैनयात्राक्रमे जातायां कार्यानदुर्घटनायाम् असौ दिवङ्गतः इति अधुनापि अविश्वसनीयम् एव। समग्रदेशस्य संस्कृतविद्वांसः नीतीशस्य परलोकगमनेन दुःखिताः सन्तः जनसञ्चारमाध्यमेषु शोकवचांसि लिखितवन्तः। अल्पीयसि एव वयसि असौ मेधावी, मनस्वी, संस्कृतजगतः च उदीयमानः तारकः इहलोकं पर्यत्यजत्। अथ समग्रं संस्कृतजगत् निःशब्दम् अकरोत्। दिवङ्गतः पुण्यात्मा एषः वैकुण्ठम् अधितिष्ठेत् इत्येषा एव नः कामाः श्रद्धाञ्जलिः च। देहो देवालयः प्रोक्तः, जीवो देवः सनातनः। त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। गवीषद्विवेदिविहितं वार्तावलिवृत्तं डीडी न्यूज़। नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। यद्यपि ज्ञातः अस्ति एषः सिद्धान्तः सर्वसामान्येनापि, तथापि प्रियस्य गमनं कस्य चेतः न रोदयति। दूरदर्शन समाचारे अस्माकं सहकर्मी सम्पादकः प्रवाचकः च यदा प्रभृति इहलोकं पर्यत्यजत् तदा प्रभृति रोदति अस्माकं चेतः। केन्द्रजप्रभागे एतस्य एव स्मितवदनस्य युवविदुषः कीर्तिशेषस्य नीतीशभारद्वाजस्य स्मृतौ अवलोकयामः तदीयं जीवनांशनिरूपकं वृत्तम्। प्रिय वीक्षकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थितः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य आचार्यः अथ केन्द्रीय योजनानां निदेशकः प्रोफेसर मधुकेश्वर भट्टवर्यः। महोदय, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतं व्याहरामि। भवतः अपि धन्यवादं विज्ञापयामि महोदय। आचार्यवर्य, सर्वादौ प्रष्टुम् इच्छामि यत् भवान् केन्द्रीय संस्कृत विश्वविद्यालये अनेकेषु पदेषु कार्यं कुर्वन् अस्ति। तत्रापि संस्कृतसंवर्धनयोजनानां भवान् निदेशकत्वमपि निभालयति। एतासां योजनानां वैशिष्ट्यं किमस्ति? महोदय, केन्द्रीयविश्वविद्यालयेन सञ्चाल्यमानाः इमाः योजनाः वस्तुतः भारतसर्वकारस्य शिक्षामन्त्रालयेन सञ्चाल्यमानाः इमाः योजनाः सन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयः नोडल् एजेन्सी रूपेण कार्यं करोति। प्रायः 13 संस्कृतसंवर्धनयोजनाः अत्र अन्तर्भवन्ति। तत्र प्रमुखाः वर्तन्ते संस्कृत अध्येतॄणां कृते छात्रवृत्तिप्रदानं प्रमुखम्। एवमेव संस्कृतविद्यालयेषु महाविद्यालयेषु ये कार्यं कुर्वन्ति अध्यापकाः तेषां कृतेपि अनुदानराशिः अनया योजनया अत्र दीयते। एवमेव शास्त्रचूडामणिः इति काचित् योजना वर्तते। ये विद्वांसः वर्तन्ते स्वगृहे अथवा महाविद्यालये ये कार्यं कुर्वन्ति, शास्त्रेषु परिश्रमं कुर्वन्ति ये विद्वांसः, तेषां कृते शास्त्रचूडामणिः इति काचित् योजना परिकल्पिता वर्तते। महोदय, भारतीयज्ञानपरम्परायां संस्कृतपालिप्राकृतानां स्रोतभाषात्वेन अङ्गीकारो भवति। पालिभाषायां कीदृशी भारतीयज्ञानपरम्परा व्यवस्था विद्यते? सत्यमस्ति इदं
प्राच्य भाषासु संस्कृतं पाली प्राकृत इति भाषात्रयं विद्यते। यत्र भारतीय ज्ञानपरम्परा विद्यते तत्र च पाली भाषायां बहवः तादृशाः विषयाः सन्ति। त्रिपिटकस्तु तत्र वर्तते एव, किन्तु अत्र व्याकरणशास्त्रे बहवः ग्रन्थाः सन्ति। तत्र प्रस्थानत्रयं वर्तते। कच्यान व्याकरण संप्रदायः, मोग्गलान व्याकरण संप्रदायः, पुनश्च सद्दन इति व्याकरण संप्रदायः इति संप्रदायत्रयमस्ति। एतेषु त्रिषु अपि संप्रदायेषु प्रायः 150 ग्रन्थाः व्याकरणशास्त्रे एव रचिताः सन्ति। अत्र अलङ्कारशास्त्रीय ग्रन्थाः सन्ति, छन्दशास्त्रीय ग्रन्थाः सन्ति, उत्तोदय इत्यादयः। पुनश्च आयुर्विज्ञान संबद्धाः ग्रन्थाः लभ्यन्ते, यथा भेषज मंजूषा इत्यादयः। अतः अहं चिन्तयामि अत्र भारतीय ज्ञान परंपरायाम् अस्याः भाषायाः अत्यधिकं महत्त्वम् अस्ति। अत्र च महान् ज्ञानराशिः लभ्यते इति। तत्र संस्कृतपरिवारस्य कृते भवतां सन्देशः कः, भवताम् उपदेशश्च कः? प्रचारार्थं सर्वे संस्कृतज्ञाः, संस्कृताभिमानिनः एकत्र समाहिताः भवेयुः। सङ्घीयशक्तिः कलयुगे, यदि सङ्घशक्तिः जागृता भवति एतादृश किमपि कर्तुं शक्यते। तद्दृष्ट्या एतादृश संस्कृतपरिरक्षणस्य यः उद्देशः वर्तते सः महान् उद्देशः इति वयं चिन्तयामः। महोदय, एतस्यां परियोजनान्तर्गतं सूचीपत्रनिर्माणकार्ये सम्पूर्णभारतात् प्रायः 31 पाण्डुलिपीनां वर्णानुक्रमेण सङ्कलनं विहितम्। एतस्मिन् महनीयकार्ये कानि कानि सम्भावनानि समक्षमायातानि? विविधेभ्यः स्थानेभ्यः अधिगतानां पाण्डुलिपीनां तथ्येषु समानतायाः अभावः आसीत्। सर्वासामपि पाण्डुलिपीनां सूच्यां तथ्यप्रदाने समानता आनयने महत् काठिन्यम् अनुभूतम्। सूचीकरणकार्ये कुशलानां तन्त्रज्ञानानाम् अभावः अपरम् आह्वानमासीत्। नूतनानां शोधसहायकानां प्रशिक्षणपुरस्सरं कार्यसम्पादनम् इति महत् आह्वानम्। पाण्डुलिपिषु प्रयुक्तानां विविधानां लिपीनां परिचयज्ञानस्य अभावः अन्यतमम् आह्वानम्। आहत्य 31,000 पाण्डुलिपीनां सूचीनिर्माणकार्यं कठिनतमं कार्यमासीत् खलु। तथापि शोधसहायकानां प्रशिक्षणं, तेषाम् अहोरात्रं श्रमदानं तथा च समाजहिताय कार्यसम्पादनमिति मनसि निधाय कठिनतममपि इदं कार्यं सफलतया समये पूर्णतां गतम्। कैलाश जी, आपके गीतों में ओज की प्रधानता होती है। बाहुबली के लिए शिव तांडव स्तोत्र को आपने अपनी आवाज देकर एक नया ही आयाम दिया। इस अद्भुत गीत की धुन के बारे में बताएं, जो भक्ति और ओज का दिव्य संगम है। ये पूरा अध्यात्म का एक पटल है ये फिल्म बाहुबली, और संगीत उसके साथ ऐसा जैसे चोली और दामन। तो मैं आपसे ये निवेदन करता हूँ, बहुत सारे लोगों ने तो ये भी कहा कि यदि 1000 करोड़ की बाहुबली तो 500 करोड़ का उसमें कैलाश खेर का गाना, ऐसे ऐसे कॉम्प्लीमेंट उसमें आए। तो पहली बाहुबली में 3 गाने गाए थे। शुरू में लगा ये बाहुबली नाम की कोई साउथ इंडियन फिल्म बन रही है, ऐसे ही होगी, ये मन में चल रहा था। भगवान का खेल देखिए, जिसको जब हम हल्के में लेकर चले गए और जब हमने वहाँ संस्कृत में गाया, जटाकटाह संभ्रमं भ्रमन् निलिम्प निर्झरी लोलवीचि वल्लरी विराजमान मूर्धनि धगत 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 ज्वलल ललाट पट्ट पावके किशोर चंद्रशेखरे रति प्रतीक्षणम मम। कौन है वो, कौन है वो, कहाँ से वो आया, चारों दिशाओं में तेज सा वो छाया, उसकी भुजाएं बदलें कथाएं, भागीरथी तेरी तरफ शिव जी चले, देख जरा ये विचित्र माया, देख तो कौन है ये। बहुत सुंदर, अद्भुत अद्भुत। कैलाश जी, आपने विशेष संवाद के लिए समय कल्पित किया, इसके लिए वार्तावली परिवार की ओर से मैं आपका हार्दिक धन्यवाद करता हूँ। हरिओम। प्रियाः दर्शकाः,
अद्य अस्माभिः साकं संवादार्थम् उपस्थिता अस्ति डॉक्टर सुखदा, या हि भारतीयप्रौद्योगिकीसंस्थाने अध्यापनरता अस्ति। महोदय, वार्तावली परिवारपक्षतः अहं भवत्याः हार्दं स्वागतं करोमि, नमस्करोमि। धन्यवादः महोदय। महोदय, अहं प्रष्टुम् इच्छामि यत् भवती गुरुकुले अर्थात् पारम्परिकरीत्या अधीतवती, तर्हि ततः आरभ्य अत्र प्रौद्योगिकीसंस्थाने अध्यापनदायित्वपर्यन्तं भवत्याः या जीवनयात्रा अस्ति तस्मिन् विषये अस्मद्दर्शकान् बोधयतु। गुरुकुले यदि गुरुकुलम् इति वदामश्चेत् तदपि रामायणे महाभारते वा यादृशं गुरुकुलं दृश्यते तादृशे पारम्परिकगुरुकुले मम अध्ययनम् अभवत्। तत्र अहं 6ठ्यां कक्षायां प्रवेशं कृतवती। मम पिता तत्र प्रवेशितवान् माम्। तत्र संस्कृतम् अधीतवती, मया बहूनि वस्तूनि दृष्टानि। तत्र इदमपि जातं यत् संस्कृतं सङ्गणकाय अत्यन्त उपयोगी भाषा रूपेण वर्तते। महोदय, भारतीयप्रौद्योगिकीसंस्थानेषु संस्कृतस्य अध्ययनं भवति। अहं तस्य संस्कृतशिक्षणस्य प्रारूपविषये किञ्चित् ज्ञातुम् इच्छामि। प्रौद्योगिकीसंस्थाने संस्कृतस्य अध्ययनम् अध्यापनं भवति, परन्तु केवलं भाषारूपेण एव न भवति। भाषारूपेण अपि शिबिराणि चलन्ति, संस्कृतभारत्याः शिबिराणि चलन्ति। तत्रत्याः अध्यापकाः अपि कक्षाः चालयन्ति, परन्तु तावदेव पर्याप्तं न। प्रायोगिकं ज्ञानम् अपेक्षते, अप्लैड् संस्कृतम् अपेक्षितं भवति। महोदय, भवत्या अस्माकं कृते अस्माकं कार्यक्रमार्थं समयः कल्पितः, तदर्थं भूरिशः धन्यवादः। नमो नमः। यद्यपि सत्यं तथापि अविश्वसनीयम् एतत्। नीतीशभारद्वाजगमनं संस्कृतपरिवाराय महत् क्षतिकारकम्। कालो न यातो वयमेव याताः। याते इह संसारे तत्त्वबोधपुरस्सरं नियतं तु अवश्यं कर्तव्यम् इति सर्वेपि वयं जानीमः। अतः नियते कार्यक्रमे अधुना अग्रे सरामः, तत्त्वबोधकं संस्कृतनिर्झरीक्रमं च प्रस्तुमः। कर्मणैव हि संसिद्धिम् लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन, सुखं वा यदि वा दुःखं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। वीक्षकाः, अद्यतने कार्यक्रमे अधुना एतावदेव। शोकाकुलः वार्तावली परिवारः दिवंगताय नीतीशभारद्वाजस्य आत्मने पुनरपि श्रद्धासुमनांसि समर्पयति। तावत् न हि कश्चित् विजानाति किं कस्य श्वो भविष्यति। अतः श्वः करणीयानि कुर्यादद्यैव बुद्धिमान्। नमो नमः। मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डवः, सद्भावे साधुभावे च प्रशस्ते कर्मणि तथा
संजय उवाच यत्र